ॐ गं गणपतये नमः। मित्रांनो, देव म्हणजे भक्तीचा सागर, देव म्हणजे मायेची घागर। चांगली बुद्धी देतो तो देव, चांगले विचार देतो तो देवच। असं म्हणतात, देवभावाचा भुकेला, देवभक्तीचा भुकेला। म्हणून तर रोज संध्याकाळी आईनं देवापुढे दिवा लावला की हात पाय स्वच्छ धुवून आपण प्रार्थना करतो। घरातली पीडा बाहेर जावो, बाहेरची लक्ष्मी घरात येवो असं म्हणून सर्वांना उदंड आयुष्य लाभो अशी प्रार्थना त्या देवबाप्पाला करतो। प्रार्थना म्हटल्याने आपलं मन शांत होतं, चांगले विचार सुचतात। हीच आहे शक्ती खऱ्या प्रार्थनेची। चला तर मग बालमित्रांनो, दोन्ही हात जोडून अगदी शांतपणे देवासमोर बसून प्रार्थना करूया, चांगली बुद्धी देणाऱ्या देवबाप्पाची। सकाळी उठल्याबरोबर आपल्या तळहातांकडे बघत म्हणायचं, कराग्रे वसते लक्ष्मीः, कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमध्ये सरस्वती, करमूले तु गोविन्दः, करमूले तु गोविन्दः, प्रभाते करदर्शनम्, प्रभाते करदर्शनम्। आता पठण करू गायत्री मंत्राचं। ॐ भूर्भुवः स्वः, ॐ भूर्भुवः स्वः, तत्सवितुर्वरेण्यं, तत्सवितुर्वरेण्यं, भर्गो देवस्य धीमहि, भर्गो देवस्य धीमहि, धियो यो नः प्रचोदयात्, धियो यो नः प्रचोदयात्। यानंतर शुभम करोती, शांताकारम, गुरुवंदना आणि श्री रामरक्षा स्तोत्र यांचं पठण करायचं आहे। शुभं करोति कल्याणं, शुभं करोति कल्याणं, आरोग्यं धनसंपदा, आरोग्यं धनसंपदा, शत्रुबुद्धिविनाशाय, शत्रुबुद्धिविनाशाय, दीपज्योतिर्नमोऽस्तु ते, दीपज्योतिर्नमोऽस्तु ते, दिव्या दिव्या दीपत्कार, दिव्या दिव्या दीपत्कार, कानी कुंडल मोतीहार, कानी कुंडल मोतीहार, दिव्याला पाहून नमस्कार, दिव्याला पाहून नमस्कार, दिवा लावला देवापाशी, दिवा लावला देवापाशी, उजेड पडला विष्णुपाशी, उजेड पडला विष्णुपाशी, माझा नमस्कार सर्व देवांपाशी, माझा नमस्कार सर्व देवांपाशी। शान्ताकारं भुजगशयनं, शान्ताकारं भुजगशयनं, पद्मनाभं सुरेशं, पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं, विश्वाधारं गगनसदृशं, मेघवर्णं शुभांगं, मेघवर्णं शुभांगं, लक्ष्मीकान्तं कमलनयनं, लक्ष्मीकान्तं कमलनयनं, योगिभिर्ध्यानगम्यं, योगिभिर्ध्यानगम्यं, वन्दे विष्णुं भवभयहरं, वन्दे विष्णुं भवभयहरं, सर्वलोकैकनाथं, सर्वलोकैकनाथं। गुरुर्ब्रह्मा गुरुर्विष्णुः, गुरुर्ब्रह्मा गुरुर्विष्णुः, गुरुर्देवो महेश्वरः, गुरुर्देवो महेश्वरः। परमेश्वरः। गुरुः साक्षात् परब्रह्म। गुरुः साक्षात् परब्रह्म। तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य। बुधकौशिकऋषिः। बुधकौशिकऋषिः। श्रीसीतारामचन्द्रो देवता। श्रीसीतारामचन्द्रो देवता। अनुष्टुप् छन्दः। अनुष्टुप् छन्दः। सीताशक्तिः। सीताशक्तिः। श्रीमद्हनुमान् कीलकम्। श्रीमद्हनुमान् कीलकम्। श्रीरामचन्द्रप्रीत्यर्थे। श्रीरामचन्द्रप्रीत्यर्थे। जपे विनियोगः। जपे विनियोगः। अथ ध्यानम्। अथ ध्यानम्। ध्यायेदाजानुबाहुम्। ध्यायेदाजानुबाहुम्। धृतशरधनुषम्। धृतशरधनुषम्। बद्धपद्मासनस्थम्। बद्धपद्मासनस्थम्। पीतं वासोवसानम्। पीतं वासोवसानम्। नवकमलदलस्पर्धिनेत्रं प्रसन्नम्। नवकमलदलस्पर्धिनेत्रं प्रसन्नम्। वामाङ्कारूढसीता। वामाङ्कारूढसीता। मुखकमलमिलल्लोचनं नीरदाभम्। मुखकमलमिलल्लोचनं नीरदाभम्। नानालङ्कारदीप्तम्। नानालङ्कारदीप्तम्। दधतमुरुजटामण्डनं रामचन्द्रम्। दधतमुरुजटामण्डनं रामचन्द्रम्। इति ध्यानम्। इति ध्यानम्। चरितं रघुनाथस्य। चरितं रघुनाथस्य। शतकोटिप्रविस्तरम्। शतकोटिप्रविस्तरम्। एकैकमक्षरं पुंसाम्। एकैकमक्षरं पुंसाम्। महापातकनाशनम्। महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामम्। ध्यात्वा नीलोत्पलश्यामम्। रामं राजीवलोचनम्। रामं राजीवलोचनम्। जानकीलक्ष्मणोपेतम्। जानकीलक्ष्मणोपेतम्। जटामुकुटमण्डितम्। जटामुकुटमण्डितम्। सासितूणधनुर्बाण। सासितूणधनुर्बाण। पाणिन्नक्तं चरान्तकम्। पाणिन्नक्तं चरान्तकम्। स्वलीलया जगत्रातुम्। स्वलीलया जगत्रातुम्। आविर्भूतमजं विभुम्। आविर्भूतमजं विभुम्। रामरक्षां पठेत् प्राज्ञः। रामरक्षां पठेत् प्राज्ञः। पापघ्नीं सर्वकामदाम्। पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु। शिरो मे राघवः पातु। भालं दशरथात्मजः। भालं दशरथात्मजः। कौसल्येयो दृशौ पातु। कौसल्येयो दृशौ पातु। विश्वामित्रप्रियः श्रुती। विश्वामित्रप्रियः श्रुती। घ्राणं पातु मखत्राता। घ्राणं पातु मखत्राता। मुखं सौमित्रिवत्सलः। मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु। जिह्वां विद्यानिधिः पातु। कण्ठं भरतवन्दितः। कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु। स्कन्धौ दिव्यायुधः पातु। भुजौ भग्नेशकार्मुकः। भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु। करौ सीतापतिः पातु। हृदयं जामदग्न्यजित्। हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी। मध्यं पातु खरध्वंसी। नाभिं जाम्बवदाश्रयः। नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिं पातु। सुग्रीवेशः कटिं पातु। सक्तिनी हनुमत्प्रभुः। सक्तिनी हनुमत्प्रभुः। ऊरू रघूत्तमः पातु। ऊरू रघूत्तमः पातु। रक्षः कुलविनाशकृत्। रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु। जानुनी सेतुकृत् पातु। जङ्घे दशमुखान्तकः। जङ्घे दशमुखान्तकः। पादौ बिभीषणश्रीदः। पादौ बिभीषणश्रीदः। पातु रामोऽखिलं वपुः। पातु रामोऽखिलं वपुः। एतां रामबलोपेतां। एतां रामबलोपेतां। रक्षां यः सुकृती पठेत्। रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री। सचिरायुः सुखी पुत्री। विजयी विनयी भवेत्। विजयी विनयी भवेत्। पातालभूतलौ व्योम। पातालभूतलौ व्योम। चारिणश्छद्मचारिणः। चारिणश्छद्मचारिणः। न द्रष्टुमपि शक्तास्ते। न द्रष्टुमपि शक्तास्ते। रक्षितं रामनामभिः। रक्षितं रामनामभिः। रामेति रामभद्रेति। रामेति रामभद्रेति। रामचन्द्रेति वा स्मरन्। रामचन्द्रेति वा स्मरन्। नरो न लिप्यते पापैर्। नरो न लिप्यते पापैर्। भुक्तिं मुक्तिं च विन्दति। भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रेकमन्त्रेण। जगज्जैत्रेकमन्त्रेण। रामनाम्नाभिरक्षितम्। रामनाम्नाभिरक्षितम्। यः कण्ठे धारयेत्तस्य। यः कण्ठे धारयेत्तस्य। करस्थाः सर्वसिद्धयः। करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदम्। वज्रपञ्जरनामेदम्। यो रामकवचं स्मरेत्। यो रामकवचं स्मरेत्। अव्याहताज्ञः सर्वत्र। अव्याहताज्ञः सर्वत्र। लभते जयमङ्गलम्। लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने। आदिष्टवान् यथा स्वप्ने। राम रक्षामि मां हरः। राम रक्षामि मां हरः। तथा लिखितवान् प्रातः। तथा लिखितवान् प्रातः। प्रबुद्धो बुधकौशिकः। प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणाम्। आरामः कल्पवृक्षाणाम्। विरामः सकलापदाम्। विरामः सकलापदाम्। अभिरामस्त्रिलोकानाम्। अभिरामस्त्रिलोकानाम्। रामः श्रीमान् सनः प्रभुः। रामः श्रीमान् सनः प्रभुः। तरुणौ रूपसम्पन्नौ। तरुणौ रूपसम्पन्नौ। सुकुमारौ महाबलौ। सुकुमारौ महाबलौ। पुण्डरीकविशालाक्षौ। पुण्डरीकविशालाक्षौ। चीरकृष्णाजिनाम्बरौ। चीरकृष्णाजिनाम्बरौ। फलमूलाशिनौ दान्तौ। फलमूलाशिनौ दान्तौ। तापसौ ब्रह्मचारिणौ। तापसौ ब्रह्मचारिणौ। पुत्रौ दशरथस्यैतौ। पुत्रौ दशरथस्यैतौ। भ्रातरौ रामलक्ष्मणौ। भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां। शरण्यौ सर्वसत्त्वानां। श्रेष्ठौ सर्वधनुष्मतां। श्रेष्ठौ सर्वधनुष्मतां। रक्षः कुलनिहन्तारौ। रक्षः कुलनिहन्तारौ। त्रायेतां नो रघूत्तमौ। त्रायेतां नो रघूत्तमौ। आत्तसज्जधनुषा विषुस्पृशा। आत्तसज्जधनुषा विषुस्पृशा। वक्षया शुगनिषङ्गसङ्गिनौ। वक्षया शुगनिषङ्गसङ्गिनौ। रक्षणाय मम रामलक्ष्मणौ। रक्षणाय मम रामलक्ष्मणौ। अग्रतः पथि सदैव गच्छताम्। अग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी। सन्नद्धः कवची खड्गी। चापबाणधरो युवा। चापबाणधरो युवा। गच्छन् मनोरथोऽस्माकम्। गच्छन् मनोरथोऽस्माकम्। रामः पातु स लक्ष्मणः। रामः पातु स लक्ष्मणः। रामो दाशरथिः शूरो। रामो दाशरथिः शूरो। लक्ष्मणानुचरो बली। लक्ष्मणानुचरो बली। काकुत्स्थः पुरुषः पूर्णः। काकुत्स्थः पुरुषः पूर्णः। कौसल्येयो रघूत्तमः। कौसल्येयो रघूत्तमः। वेदान्तवेद्यो यज्ञेशः। वेदान्तवेद्यो यज्ञेशः। पुराणपुरुषोत्तमः। पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान्। जानकीवल्लभः श्रीमान्। अप्रमेयपराक्रमः। अप्रमेयपराक्रमः। इत्येतानि जपन्नित्यम्। इत्येतानि जपन्नित्यम्। मद्भक्तश्रद्धयान्वितः। मद्भक्तश्रद्धयान्वितः। अश्वमेधाधिकं पुण्यम्। अश्वमेधाधिकं पुण्यम्। सम्प्राप्नोति न संशयः। सम्प्राप्नोति न संशयः। रामं दूर्वादलश्यामम्। रामं दूर्वादलश्यामम्। पद्माक्षं पीतवाससम्। पद्माक्षं पीतवाससम्। स्तुवन्ति नामभिर्दिव्यैर्। स्तुवन्ति नामभिर्दिव्यैर्। न ते संसारिणो नराः। न ते संसारिणो नराः। रामं लक्ष्मणपूर्वजं रघुवरम्। रामं लक्ष्मणपूर्वजं रघुवरम्। सीतापतिं सुन्दरम्। सीतापतिं सुन्दरम्। काकुत्स्थं करुणार्णवं गुणनिधिम्। काकुत्स्थं करुणार्णवं गुणनिधिम्। विप्रप्रियं धार्मिकम्। विप्रप्रियं धार्मिकम्। राजेन्द्रं सत्यसन्धम्। राजेन्द्रं सत्यसन्धम्। दशरथतनयम्। दशरथतनयम्। श्यामलं शान्तमूर्तिम्। श्यामलं शान्तमूर्तिम्। वन्दे लोकाभिरामम्। वन्दे लोकाभिरामम्। रघुकुलतिलकम्। रघुकुलतिलकम्। राघवं रावणारिम्। राघवं रावणारिम्। रामाय रामभद्राय। रामाय रामभद्राय। रामचन्द्राय वेधसे। रामचन्द्राय वेधसे। रघुनाथाय नाथाय। रघुनाथाय नाथाय। सीतायाः पतये नमः। सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम। रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि। श्रीरामचन्द्र चरणौ मनसा स्मरामि। श्रीरामचन्द्र चरणौ वचसा गृह्णामि। श्रीरामचन्द्र चरणौ वचसा गृह्णामि। श्रीरामचन्द्र चरणौ शिरसा नमामि। श्रीरामचन्द्र चरणौ शिरसा नमामि। श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्। सर्वस्वं मे रामचन्द्रो दयालुर्। नान्यं जाने नैव जाने न जाने। नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य। दक्षिणे लक्ष्मणो यस्य। वामे तु जनकात्मजा। वामे तु जनकात्मजा। पुरतो मारुतिर्यस्य। पुरतो मारुतिर्यस्य। तं वन्दे रघुनन्दनं। तं वन्दे रघुनन्दनम्। लोकाभिरामं रणरङ्गधीरम्। लोकाभिरामं रणरङ्गधीरम्। राजीवनेत्रं रघुवंशनाथं। राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरं तं। कारुण्यरूपं करुणाकरं तं। श्रीरामचन्द्रं शरणं प्रपद्ये। श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं। मनोजवं मारुततुल्यवेगं। जितेन्द्रियं बुद्धिमतां वरिष्ठं। जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं। वातात्मजं वानरयूथमुख्यं। श्रीरामदूतं शरणं प्रपद्ये। श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति। कूजन्तं राम रामेति। मधुरं मधुराक्षरम्। मधुरं मधुराक्षरम्। आरुह्य कविताशाखाम्। आरुह्य कविताशाखाम्। वन्दे वाल्मीकिकोकिलम्। वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारम्। आपदामपहर्तारम्। दातारं सर्वसम्पदाम्। दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामम्। लोकाभिरामं श्रीरामम्। भूयो भूयो नमाम्यहम्। भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम्। भर्जनं भवबीजानाम्। अर्जनं सुखसम्पदाम्। अर्जनं सुखसम्पदाम्। तर्जनं यमदूतानाम्। तर्जनं यमदूतानाम्। राम रामेति गर्जनम्। राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते। रामो राजमणिः सदा विजयते। रामं रमेशं भजे। रामं रमेशं भजे। रामेणाभिहता निशाचरचमू। रामेणाभिहता निशाचरचमू। रामाय तस्मै नमः। रामाय तस्मै नमः। रामान्नास्ति परायणं परतरम्। रामान्नास्ति परायणं परतरम्। रामस्य दासोऽस्म्यहम्। रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे। रामे चित्तलयः सदा भवतु मे। भो राम मामुद्धर। भो राम मामुद्धर। राम रामेति रामेति। राम रामेति रामेति। रमे रामे मनोरमे। रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं। सहस्रनाम तत्तुल्यं। राम नाम वरानने। राम नाम वरानने। इति श्रीबुधकौशिकविरचितं। इति श्रीबुधकौशिकविरचितं। श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीसीतारामचन्द्रार्पणमस्तु। श्रीसीतारामचन्द्रार्पणमस्तु। बुद्धिमांद्य नष्ट होण्यासाठी ही सरस्वती देवीची उपासना आहे। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। श्री गणेशाय नमः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं। प्रणम्य शिरसा देवं। गौरीपुत्रं विनायकं। गौरीपुत्रं विनायकं। भक्तावासं स्मरेन्नित्यं। भक्तावासं स्मरेन्नित्यम्। आयुः कामार्थसिद्धये। आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च। प्रथमं वक्रतुण्डं च। एकदन्तं द्वितीयकम्। एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षम्। तृतीयं कृष्णपिङ्गाक्षम्। गजवक्त्रं चतुर्थकम्। गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च। लम्बोदरं पञ्चमं च। षष्ठं विकटमेव च। षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं। सप्तमं विघ्नराजेन्द्रं। धूम्रवर्णं तथाष्टमं। धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं च। नवमं भालचन्द्रं च। दशमं तु विनायकं। दशमं तु विनायकम्। एकादशं गणपतिम्। एकादशं गणपतिम्। द्वादशं तु गजाननम्। द्वादशं तु गजाननम्। द्वादशैतानि नामानि। द्वादशैतानि नामानि। त्रिसन्ध्यं यः पठेन्नरः। त्रिसन्ध्यं यः पठेन्नरः। न च विघ्नभयं तस्य। न च विघ्नभयं तस्य। सर्वसिद्धिकरं प्रभोः। सर्वसिद्धिकरं प्रभोः। विद्यार्थी लभते विद्यां। विद्यार्थी लभते विद्यां। धनार्थी लभते धनम्। धनार्थी लभते धनम्। पुत्रार्थी लभते पुत्रान्। पुत्रार्थी लभते पुत्रान्। मोक्षार्थी लभते गतिम्। मोक्षार्थी लभते गतिम्। जपेद्गणपतिस्तोत्रम्। जपेद्गणपतिस्तोत्रम्। षड्भिर्मासैः फलं लभेत। षड्भिर्मासैः फलं लभेत। संवत्सरेण सिद्धिं च। संवत्सरेण सिद्धिं च। लभते नात्र संशयः। लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च। अष्टभ्यो ब्राह्मणेभ्यश्च। लिखित्वा यः समर्पयेत्। लिखित्वा यः समर्पयेत्। तस्य विद्या भवेत् सर्वा। तस्य विद्या भवेत् सर्वा। गणेशस्य प्रसादतः। गणेशस्य प्रसादतः। इति श्रीनारदपुराणे। इति श्रीनारदपुराणे। संकष्टनाशनं नाम। सङ्कष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। श्रीगणपतिस्तोत्रं सम्पूर्णम्। शक्ती आणि भक्ती यांचं एकरूप श्री हनुमान। मारुती स्तोत्रानं त्याचं स्मरण करूया। भीमरूपी महारुद्रा भीमरूपी महारुद्रा वज्रहनुमान मारुती वज्रहनुमान मारुती वनारी अंजनी सूता वनारी अंजनी सूता रामदूता प्रभञ्जना रामदूता प्रभञ्जना महाबली प्राणदाता महाबली प्राणदाता सकळा उठवी बळे सकळा उठवी बळे सौख्यकारी दुःखहारी सौख्यकारी दुःखहारी दूत वैष्णव गायका दूत वैष्णव गायका दीनानाथा हरिरूपा दीनानाथा हरिरूपा सुंदरा जगदांतरा सुंदरा जगदांतरा पाताल देवता हंता पाताल देवता हंता भव्य सिंदूरलेपना भव्य सिंदूरलेपना लोकनाथा जगन्नाथा लोकनाथा जगन्नाथा प्राणनाथा पुरातना प्राणनाथा पुरातना पुण्यवंता पुण्यशीला पुण्यवंता पुण्यशीला पावना परितोषका पावना परितोषका ध्वजांगे उचली बाहो ध्वजांगे उचली बाहो आवेशे लोटला पुढे आवेशे लोटला पुढे काळाग्नि काळ रुद्राग्नि काळाग्नि काळ रुद्राग्नि देखता कापती भये देखता कापती भये ब्रह्मांडे मायली नेणो ब्रह्मांडे मायली नेणो आवळे दंतपंगती आवळे दंतपंगती नेत्राग्नि चालिल्या ज्वाळा नेत्राग्नि चालिल्या ज्वाळा भ्रुकुटी ताठिल्या बळे भ्रुकुटी ताठिल्या बळे पुच्छते मुरडिले माथा पुच्छते मुरडिले माथा किरीटी कुंडलेवरी किरीटी कुंडलेवरी सुवर्णकटिका सोटी सुवर्णकटिका सोटी घंटा किंकिणी नागरा घंटा किंकिणी नागरा ठकारे पर्वता ऐसा ठकारे पर्वता ऐसा नेटका सडपातळू नेटका सडपातळू चपळांग पाहता मोठे चपळांग पाहता मोठे महाविद्युल्लते परी महाविद्युल्लते परी कोटीच्या कोटी उड्डाणे कोटीच्या कोटी उड्डाणे झेपावे उत्तरेकडे झेपावे उत्तरेकडे मंदाद्रिसारिखा द्रोणू मंदाद्रिसारिखा द्रोणू क्रोधे उत्पाटिला बळे क्रोधे उत्पाटिला बळे आणिला मागुती नेला आणिला मागुती नेला आला गेला मनोगती आला गेला मनोगती मनासी टाकिले मागे मनासी टाकिले मागे गतीसी तुळणानसे गतीसी तुळणानसे अणुपासोनि ब्रह्मांडा अणुपासोनि ब्रह्मांडा एवढा होत जातसे एवढा होत जातसे तयासी तुळणा कोठे तयासी तुळणा कोठे मेरुमांदार धाकुटे मेरुमांदार धाकुटे ब्रह्मांडा भोवते वेढे ब्रह्मांडा भोवते वेढे वज्रपुच्छे करू शके वज्रपुच्छे करू शके तयासी तुळणा कैची। तयासी तुलना कैची। ब्रह्मांडी पाहता नसे। ब्रह्मांडी पाहता नसे। आरक्त देखिले डोळा। आरक्त देखिले डोळा। ग्रासिले सूर्यमंडळा। ग्रासिले सूर्यमंडळा। वाढता वाढता वाढे। वाढता वाढता वाढे। भेदिले शून्यमंडळा। भेदिले शून्यमंडळा। धनधान्य पशुवृद्धी। धनधान्य पशुवृद्धी। पुत्रपौत्र समग्रही। पुत्रपौत्र समग्रही। पावती रूपविद्यादि। पावती रूपविद्यादि। स्तोत्रपाठे करुनिया। स्तोत्रपाठे करुनिया। भूतप्रेतसमन्धादि। भूतप्रेतसमन्धादि। रोगव्याधिसमस्तहि। रोगव्याधिसमस्तहि। नासती तुटती चिन्ता। नासती तुटती चिन्ता। आनन्दे भीमदर्शने। आनन्दे भीमदर्शने। हे धरा पन्धरा श्लोकी। हे धरा पन्धरा श्लोकी। लाभली शोभली बरी। लाभली शोभली बरी। दृढदेहो निसन्देहो। दृढदेहो निसन्देहो। संख्या चन्द्रकळा गुणे। संख्या चन्द्रकळा गुणे। रामदासी अग्रगण्यू। रामदासी अग्रगण्यू। कपिकुळासी मण्डणू। कपिकुळासी मण्डणू। रामरूपी अंतरात्मा। रामरूपी अंतरात्मा। दर्शने दोषनासति। दर्शने दोषनासति। इति श्रीरामदासकृतम्। इति श्रीरामदासकृतम्। सङ्कटनिरसनम्। सङ्कटनिरसनम्। मारुतिस्तोत्रं सम्पूर्णम्। मारुतिस्तोत्रं सम्पूर्णम्। आता आपण गणपती अथर्व शीर्षाचं पठण करणार आहोत। ॐ नमस्ते गणपतये। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यम्। त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि। ऋतं वच्मि। सत्यं वच्मि। सत्यं वच्मि। अवत्वं माम्। अवत्वं माम्। अववक्तारम्। अववक्तारम्। अवश्रोतारम्। अवश्रोतारम्। अवदातारम्। अवदातारम्। अवधातारम्। अवधातारम्। अवानूचानमवशिष्यम्। अवानूचानमवशिष्यम्। अवपश्चात्तात्। अवपश्चात्तात्। अवपुरस्तात्। अवपुरस्तात्। अवोत्तरात्तात्। अवोत्तरात्तात्। अवदक्षिणात्तात्। अवदक्षिणात्तात्। अवचोर्ध्वात्तात्। अवचोर्ध्वात्तात्। अवाधरात्तात्। अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं गुणत्रयातीतः। त्वं देहत्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निः। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निः। त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य। गणादिं पूर्वमुच्चार्य। वर्णादिं तदनन्तरम्। वर्णादिं तदनन्तरम्। अनुस्वारः परतरः। अनुस्वारः परतरः। अर्धेन्दुलसितम्। अर्धेन्दुलसितम्। तारेण रुद्धम्। तारेण रुद्धम्। एतत्तव मनुस्वरूपम्। एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम्। गकारः पूर्वरूपम्। अकारो मध्यमरूपम्। अकारो मध्यमरूपम्। अनुस्वारश्चान्त्यरूपम्। अनुस्वारश्चान्त्यरूपम्। बिन्दुरुत्तररूपम्। बिन्दुरुत्तररूपम्। नादः सन्धानम्। नादः सन्धानम्। संहिता सन्धिः। संहिता सन्धिः। सैषा गणेशविद्या। सैषा गणेशविद्या। गणकऋषिः। गणकऋषिः। निचृद्गायत्री छन्दः। निचृद्गायत्री छन्दः। गणपतिर्देवता। गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। एकदन्ताय विद्महे। एकदन्ताय विद्महे। वक्रतुण्डाय धीमहि। वक्रतुण्डाय धीमहि। तन्नो दन्ती प्रचोदयात्। तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तम्। एकदन्तं चतुर्हस्तम्। पाशमङ्कुशधारिणम्। पाशमङ्कुशधारिणम्। रदं च वरदं हस्तैर्। रदं च वरदं हस्तैर्। बिभ्राणं मूषकध्वजम्। बिभ्राणं मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं। रक्तगन्धानुलिप्ताङ्गं। रक्तगन्धानुलिप्ताङ्गं। रक्तपुष्पैः सुपूजितं। रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं। भक्तानुकम्पिनं देवं। जगत्कारणमच्युतं। जगत्कारणमच्युतं। आविर्भूतं च सृष्ट्यादौ। आविर्भूतं च सृष्ट्यादौ। प्रकृतेः पुरुषात् परम्। प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यम्। एवं ध्यायति यो नित्यम्। स योगी योगिनां वरः। स योगी योगिनां वरः। नमो व्रातपतये। नमो व्रातपतये। नमो गणपतये। नमो गणपतये। नमः प्रमथपतये। नमः प्रमथपतये। नमस्तेऽस्तु लम्बोदराय। नमस्तेऽस्तु लम्बोदराय। एकदन्ताय। एकदन्ताय। विघ्ननाशिने शिवसुताय। विघ्ननाशिने शिवसुताय। श्रीवरदमूर्तये नमो नमः। श्रीवरदमूर्तये नमो नमः। इति श्रीगणपति अथर्वशीर्षं समाप्तम्। इति श्रीगणपति अथर्वशीर्षं समाप्तम्। चांगली गोष्ट करण्यापूर्वी देवाची प्रार्थना करतात। जेवण करण्याआधी श्रीहरीचं नाव असं घ्यावं। वदनी कवळ घेता नाम घ्या श्रीहरीचे। वदनी कवळ घेता नाम घ्या श्रीहरीचे। सहज हवन होते नाम घेता फुकाचे। सहज हवन होते नाम घेता फुकाचे। जीवन करी जीवित्वा अन्न हे पूर्ण ब्रह्म। जीवन करी जीवित्वा अन्न हे पूर्ण ब्रह्म। उदर भरण नोहे जाणिजे यज्ञकर्म। उदर भरण नोहे जाणिजे यज्ञकर्म। जय जय रघुवीर समर्थ। जय जय रघुवीर समर्थ। मित्रांनो, या पठणाचा समारोप करूया काही संस्कृत सुभाषितांनी। क्षणशः कणशश्चैव। क्षणशः कणशश्चैव। विद्यामर्थं च साधयेत्। विद्यामर्थं च साधयेत्। क्षणत्यागे कुतो विद्या। क्षणत्यागे कुतो विद्या। कणत्यागे कुतो धनम्। कणत्यागे कुतो धनम्। क्षणाक्षणाने विद्या मिळवावी व कणाकणाने धन मिळवावे। क्षण सोडला म्हणजेच वाया घालवला तर विद्या कशी मिळणार व कण वाया घालवला तर धन कसे मिळणार। सुखार्थी चेत् त्यजेत् विद्यां। सुखार्थी चेत् त्यजेत् विद्यां। विद्यार्थी चेत् त्यजेत् सुखं। विद्यार्थी चेत् त्यजेत् सुखं। सुखार्थिनः कुतो विद्या। सुखार्थिनः कुतो विद्या। कुतो विद्यार्थिनः सुखं। कुतो विद्यार्थिनः सुखं। सुखाची इच्छा असेल तर विद्या म्हणजेच शिक्षण सोडावे। विद्यार्जनाची इच्छा असेल त्याने सुख सोडावे। सुखार्थी माणसाला विद्या कोठून मिळेल आणि विद्यार्थ्याला सुख कसे मिळेल। विद्वत्वं च नृपत्वं च। विद्वत्वं च नृपत्वं च। नैव तुल्यं कदाचन। नैव तुल्यं कदाचन। स्वदेशे पूज्यते राजा। स्वदेशे पूज्यते राजा। विद्वान् सर्वत्र पूज्यते। विद्वान् सर्वत्र पूज्यते। विद्वत्ता आणि राजेपणा यांची तुलना कधीही करू नये। राजा फक्त स्वतःच्या देशातच पूज्य असतो, पण विद्वान मनुष्य मात्र सगळीकडे पूजनीय असतो। अलसस्य कुतो विद्या। अलसस्य कुतो विद्या। अविद्यस्य कुतो धनम्। अविद्यस्य कुतो धनम्। अधनस्य कुतो मित्रम्। अधनस्य कुतो मित्रम्। अमित्रस्य कुतः सुखम्। अमित्रस्य कुतः सुखम्। आळशी माणसाला विद्या कशी मिळेल? विद्या नसणाऱ्याला धन कोठून मिळेल? निर्धनाला मित्र कसे मिळतील आणि मित्र नसणाऱ्याला सुख कोठून मिळेल?